ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अव्ययीभावः इति अवान्तरप्रकरणं गतप्रकरणं समाप्तिमगात्। अस्य प्रकरणस्य अन्तिमः पाठः प्रवृत्तः। अस्य पाठस्य आरम्भे नपुंसकादन्यवरस्यामिति सूत्रमस्माभिः पठितं। सूत्रस्य अन्नन्तं यत्क्लीबं तदन्तात् अव्ययीभावात् तच्च वा स्यात् इति अर्थः दृष्टः। उपचर्मम् उपचर्म इति उदाहरणद्वयं साधितं। ततश्च नदीपौर्णमास्याग्रहायणीभ्यः इति अग्रिमं सूत्रं पठितं। नाम नद्यादिभ्यः एतेभ्यः शब्देभ्यः समासान्तः टच् प्रत्ययः विकल्पेन भवति अव्ययीभावसमासे। अतः उपनदम् उपनदि इति उदाहरणद्वयं तत्र साधितं। ततः उपपौर्णमासम् उपपौर्णमासि, ततः उपाग्रहायणम् उपाग्रहायणि इति इमानि उदाहरणानि दृष्टानि। ततः झयः इति अग्रिमं सूत्रम् अस्माभिः पठितं। झयन्तादव्ययीभावात् तज्वा स्यात् इति सूत्रस्य अर्थः दृष्टः। उपसमिधम् उपसमित् इति रूपद्वयम् अस्य अस्माभिः साधितं। ततः सर्वान्ते सूत्रं पठितं। गिरश्च सेनकस्य गिर्यन्तादव्ययीभावात् तज्वा स्यात् इति सूत्रस्य अस्य अर्थः दृष्टः। उपगिरम् उपगिरि इति उदाहरणद्वयं साधितम्। इत्येवम् अव्ययीभावसमासप्रकरणं सम्पन्नम्। अस्य नवमः च पाठः सम्पन्नतां गतः। मित्राणि, अधुना समासस्य द्वितीयः भेदः आरब्धो भवति। स च तत्पुरुषः। ग्रन्थकारः अग्रे कथयति अथ तत्पुरुषसमासप्रकरणं। किञ्च तत्पुरुषसमासप्रकरणस्य अस्य अयं प्रथमः पाठः अपि अस्माकं क्रमे आरब्धो भवति। तत्र प्रथमस्य अस्य पाठस्य आरम्भे व्याख्याता अपि तत्र कथयन्नस्ति अथ तत्पुरुषसमासनिरूपणं। नाम तत्पुरुषसमासः निरूप्यते इति। तत्र सूत्रम् आरभ्यते तत्पुरुषः इति। तत्र अधिकारोऽयम् इति कथ्यते। व्याख्याता अपि तत्र तत्पुरुषः प्राग् इत्युच्यते। मूले उक्तं खलु अधिकारोऽयं प्राग् बहुव्रीहेः। नाम बहुव्रीहिसमासात् प्राक् अयम् अधिकारः वर्तते इति। व्याख्याता कथयति शेषो बहुव्रीहिः इत्यतः प्राग् इत्यर्थः। नाम ततः पूर्वम् अयम् अधिकारो भवति। इतः अग्रे एतत् सूत्रादारभ्य शेषो बहुव्रीहिः इति सूत्रात् च पूर्वम् अष्टाध्याय्यां यावन्ति सूत्राणि सन्ति तानि सूत्राणि तत्पुरुषसमाससम्बद्धानि वर्तन्ते इति। सम्यक् पश्यन्तु, तत्पुरुषस्य बहवः भेदाः अस्माभिः अग्रे पठनीयाः वर्तन्ते। तत्र तत्पुरुषसमानाधिकरणः कर्मधारयभेदः पठिष्यते। यत्र पूर्वोत्तरपदयोः समानाविभक्तिः भवति सामानाधिकरण्यं भवति। ततश्च द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पञ्चमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः। ततश्च तत्पुरुषस्य अन्येपि भेदाः सन्ति। यथा नै तत्पुरुषः, द्विगुतत्पुरुषः, प्रादिसमासः भवति प्रादितत्पुरुषः, गतिसमासः भवति तत्पुरुषस्य भेदः, उपपदसमासः भवति। एवं रीत्या केचन भेदाः तत्र
अस्माभिः पठिष्यन्ते। तत्र क्रमशः यदा वयमग्रे पठन्तः गमिष्यामः अनुपदमेव सर्वस्यापि विषयस्य स्पष्टता भविष्यति। आम्, तर्हि अधुना अधिकारसूत्रं पठित्वा ततः परम् अग्रिमं सूत्रम् अधुना पठामः। तत्र द्वितीयाध्यायस्य प्रथमपादस्य 22तमं सूत्रं तत्पुरुषः इति पठितं खलु। साक्षात् अग्रिमं सूत्रं 23तमं सूत्रम् अग्रिमं भवति, तदधुना पठनीयम्। तत्र मम पुस्तके अस्य सूत्रस्य संख्या किञ्चित् नाम दोषयुक्ता जाता वर्तते, सा परिष्करणीया। तत्र 22 इति लिखितमभूत्, 23 इति संख्या भवेत्। अस्तु, कथयति अग्रे द्विगुश्च सूत्रे द्वे पदे स्तः। द्विगुः इत्येकं पदं, च इति च अपरं पदं भवति। तत्र कथ्यते, व्याख्यातरा इङ्गितं क्रियते, द्विगुरपि इति मूले द्रष्टव्यं। द्विगुरपि तत्पुरुषसंज्ञः स्यात् इति। तत्पुरुषः इत्यस्य अनुवर्तनं भवति खलु, एवं खलु। अथ द्विगुसमासः यः वर्तते तस्यापि तत्पुरुषसंज्ञा वक्तव्या इति। सम्यक् व्याख्याता कथयति, तद्धितार्थोत्तरपदसमाहारे च इति वक्ष्यमाणस्य संख्यापूर्वो दिगुः इति द्विगुसंज्ञा विधास्यते। सम्यक् तद् अनुपदमेव अग्रे स्फुटीभविष्यति। कथयति, सः द्विगुसमासोऽपि तत्पुरुषसंज्ञक इति यावत्, नाम सः द्विगुसमासः अपि तत्पुरुषसंज्ञकः भवति इति। एतत् सूत्राभावे एकसंज्ञाधिकारात् द्विगुसंज्ञया तत्पुरुषसंज्ञा बाध्या इति भावः इति। नाम एतत् नाम इदं सूत्रं यदि न स्यात् किं द्विगुश्च इति, तर्हि एकसंज्ञाधिकारात्, एकसंज्ञाधिकारः नाम आकडारादेका संज्ञा, पूर्वं पठितमस्ति अस्माभिः शब्दाधिकारे। द्विगुसंज्ञया तत्पुरुषसंज्ञा बाध्येत, नाम द्विगुसंज्ञया तत्पुरुषसंज्ञायाः बाधः क्रियेत कदा, एतत् सूत्राभावे। नाम इदं सूत्रं यदि न स्यात्, किं सूत्रं न स्यात्, द्विगुश्च इति सूत्रं यदि न क्रियेत तर्हि इदमिति मूले कथयति। ग्रन्थकारः स्वकीयं मतं प्रकटयन् अस्ति। किं कथयति, द्विगुश्च इत्येतदित्यर्थः मूले उक्तं खलु, इदं सूत्रं त्यक्तुं शक्यं, नाम द्विगुश्च इति सूत्रं न क्रियते चेदपि क्लेशो नास्ति, त्यक्तुं शक्यते इति कथयति। तर्हि द्विगुसंज्ञया तत्पुरुषसंज्ञा बाध्येत। अस्तु एवमेवमेवं द्विगुश्च इत्येतत् नाम द्विगुश्च इति सूत्रं त्यक्तुं शक्यते, एवं खलु। यदि त्यक्तम्, अधुनैव प्रयोजनम् उक्तं खलु, द्विगुश्च इति सूत्रस्य प्रयोजनं किमर्थमिदं सूत्रम् आरब्धव्यम् इति चेत् उक्तं खलु, किं नाम एकसंज्ञाधिकारात् द्विगुसंज्ञया तत्पुरुषसंज्ञा बाध्येत, नाम तत्पुरुषसंज्ञा एव अस्य न स्यात्, एवं खलु। तर्हि द्विगुसंज्ञया तत्पुरुषसंज्ञायाः बाधः स्यात् यदि इदं सूत्रं न कृतं स्यात्, एवं खलु। तदाह सङ्ख्येति कथयति, संख्यापूर्वो द्विगुश्च द्वितीयाध्यायस्य प्रथमपादस्य 52 सूत्रमिदं भवति इति पठित्वा, वस्तुतः सूत्रं किमस्ति, संख्यापूर्वो द्विगुः इति सूत्रमस्ति, च नास्ति तत्र, परन्तु संख्यापूर्वो द्विगुश्च इत्येतस्मिन् सूत्रे चकारः पठनीयः। कथयति इति पठित्वा, चकारबलेन संज्ञाद्वयसमावेशस्य सुवचत्वात्, नाम संख्यापूर्वद्विगुः इत्यत्र यदा द्विगुसंज्ञा विधीयमाना भवति तत्र तस्मिन् सूत्रे चकारस्य समावेशः कर्तव्यः।
आवदेव। चकारस्य समावेशे सति तत्र द्विगोः तत्पुरुषसङ्ख्यापूर्वः यः अस्ति तस्य तत्पुरुषसंज्ञा तु भवत्येव, द्विगुसंज्ञा अपि सुलभतया लप्स्यते। तत्र पश्यामः खलु चकार समावेशद्वारा कार्यद्वयम् अथवा गतसूत्रेण उक्तं कार्यं संज्ञाविशेषो वा यद्भवति तस्यापि समावेशः भवति। एवं खलु इत्यस्ति। संज्ञाद्वयसमावेशस्य सुवचत्वात्, नाम संज्ञाद्वयस्य समावेशः भवति, अतः सुवचत्वं भवति। नाम एवमपि वक्तुं शक्यते खलु, लाघवं भवति। कुतः द्विगुश्च इति गुरुभूतं सूत्रं कर्तव्यम् इति ग्रन्थकारः स्वकीयं मतं यच्छन्नस्ति। अग्रे कथयति, एतां पङ्क्तिं स्पष्टीकुर्वन्नस्ति व्याख्याता। सङ्ख्यापूर्वो द्विगुः इति द्विगुसंज्ञाविधायकं सूत्रं, तत्र चकारः पठनीयः। ततश्च सङ्ख्यापूर्वसमासः द्विगुसंज्ञकः तत्पुरुषसंज्ञकः च स्यात् इति लभ्यते। एवं खलु। एवञ्च चकारेण लघुना तत्पुरुषसंज्ञासमुच्चयलाभात् द्विगुश्च इति गुरुभूतं सूत्रं न कर्तव्यमित्यर्थः इति उच्यते इति दीक्षितस्य मतम्। समीचीनम्। इदानीम् अग्रे उच्यते, ननु मास्तु द्विगोः तत्पुरुषत्वं, नाम भोः संज्ञाद्वयसमावेशः कुतः, कस्य, द्विगोः, द्विगुसमासस्य द्विगुतत्पुरुषस्य तत्र द्विगुसमासस्य तत्पुरुष इत्याख्या अपि संज्ञा काचित् भवतु, कुतः, किमर्थम्? एवं खलु। मास्तु तस्य तत्पुरुषसंज्ञा, किं साधनीयं तत्पुरुषसंज्ञया इत्यतः आह किमाह समासान्तः प्रयोजनमिति। एवं खलु। समासान्तः प्रयोजनं भवति भोः। एकः समासान्तप्रत्ययः वर्तते, यः द्विगुसमासात् यः द्विगोः विधीयते, परन्तु तस्य द्विगोः तत्पुरुषसंज्ञा अस्ति चेदेव समासान्तप्रत्ययः तत्र शक्यः नान्यथा। एवं खलु। तदुदाहृत्य दर्शयति किं, पञ्चराजमिति, पञ्चानां राज्ञां समाहारः इति विग्रहे तद्धितार्थोत्तरपदसमाहारे च इति द्विगुः तस्य तत्पुरुषत्वात् राजा हस्सखिभ्यश्टच् इति टच् सनपुंसकम् इति नपुंसकत्वम्। एवं खलु। तत्र राजाः सखिभ्यश्टच् एतेन सूत्रेण समासान्तः टच् प्रत्ययः यदि कर्तव्यः राजन् इति शब्दान्तात् पञ्चराजन् इत्येतस्मात्, तर्हि पञ्चराजन् इति द्विगोः तत्पुरुषसंज्ञा अपि अपेक्षिता। यतोहि राजाः सखिभ्यश्टच् इत्यत्र तत्पुरुषस्याङ्गुले सङ्ख्या व्यजादेः इत्यतः तत्पुरुषस्य इत्यनुवर्तते। तत्र द्विगोः अनुवर्तनं नास्ति, तत्पुरुषस्य इत्यनुवर्तनं, नाम तत्पुरुषत्वमपि तस्य अपेक्षितं। तत्पुरुषत्वम् अपेक्षितमेव टज् विधानार्थं, कस्मै, राजाः सखिभ्यश्टच् इत्येतस्मै सूत्राय। तर्हि द्विगुसंज्ञा तु अस्ति एव, परन्तु तत्पुरुषसंज्ञा नास्ति। तत्पुरुषसंज्ञा यदि नास्ति तर्हि समासान्तश्टच् न स्यात्, समासान्तश्टच् यदि न स्यात् तर्हि पञ्चराजन् टच् पञ्चराजन् अ इति लोपः, पञ्चराज् अपञ्चराज सु अं पूर्वरूपादिकं कृत्वा पञ्चराजम् इति प्रयोगः नैव सिद्धः स्यात्। सोऽयमपि प्रयोगः सिद्धः भवतु इत्येतदर्थं तत्र अस्माभिः समासान्तः टच् प्रत्ययः भवतु इत्येतदर्थं द्विगोः तत्पुरुषसंज्ञा वक्तव्यैव इति। समासान्तप्रसङ्गः यत्र नास्ति तत्र कदाचित् द्विगुसंज्ञया एव निर्वाहः अपि स्यात्, परन्तु समासान्तटचः प्रसङ्गे तु तत्र तत्पुरुषसंज्ञा अपेक्षितैव, तत्पुरुषं विना टच् प्रत्ययः न शक्यः कर्तुम् इति।
सम्यक्। राजः सखिभ्यष्टचित्यादिकं तद्धितार्थोत्तरपदसमाहारे च इति च सूत्रम् एतत् सर्वम् अस्माभिः अग्रे अनुपदमेव पठिष्यते। पूर्वज्ञानं यदि ईषदस्ति तर्हि अत्रत्यस्य अवगमनस्य इतोपि काचित् सारल्यम् अस्माकं भवति। अग्रे किमुक्तं सनपुंसकम् इति नपुंसकत्वं। सम्यक्। अग्रे कथयति अकारान्तोत्तरपदो द्विगुः स्त्रियाम्। अग्रे वार्तिकमेकं पठिष्यते। यथा त्रयाणां लोकानां समाहारः त्रिलोकी इति कथयामः खलु स्त्रीलिङ्गे, तद्वत् यदि तत् नाम यस्य द्विगोः अथवा यस्य तत्पुरुषस्य अकारान्तोत्तरपदद्विगुत्वं भवति समाहारे, यः द्विगुः अकारान्तोत्तरपदत्वं भजते सः स्त्रियां भवति चेत् तत्र द्विगोः इत्यनेन ङी भवति। अतः त्रिलोकी इति सिद्ध्यति। तद्वत् प्रकृते अपि नाम उपराज नैव पञ्चराज इत्येतस्यापि अकारान्तोत्तरपदत्वं जायते एव खलु समासान्तप्रत्यये सति। अतः स्त्रियां कुतः त्रिप्रत्ययः न भवति, कुतः पञ्चराजी इति रूपं न भवति इति तत्तु न भवति। कुतः न भवति कथयति अग्रे समासान्तस्य टचः समुदायावयवत्वेन उत्तरपदावयवत्वाभावात् इति। नाम समासान्त टच् यः वर्तते सः तु समुदायावयवभूतः वर्तते, द्विगोः विहितः वर्तते सः, न तु उत्तरपदावयवभूतः सः राजन् इत्येतस्य अवयवभूतः नास्ति, परन्तु पञ्चराजन् इत्येतस्य समग्रस्य समुदायस्य अवयवः सः भवति इति कृत्वा अकारान्तोत्तरपदत्वम् अत्र अस्य समस्तपदस्य न लभ्यते। अतः स्त्रीत्वमपि अत्र न भवति। तदिदम् इतोपि स्फुटं भविष्यति यदा वयम् अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति वार्तिकम् अग्रे पठिष्यामः तदा। सम्यक्। अग्रे कथयति न च सङ्ख्यापूर्वो द्विगुः इति पाठे सङ्ख्यापूर्वो द्विगुश्च इति पाठे द्विगुतत्पुरुषसंज्ञयोः पर्यायेण प्रवृत्तिः स्यात्। पर्यायेण नाम एकस्मिन् समये तत्पुरुषः एव ततः द्विगुः इति। अतः समुच्चयार्थं द्विगुश्च इति पृथक् सूत्रम् अस्ति वाच्यं। सङ्ख्यापूर्वः इति द्विगुः इति च योगौ विभज्य पूर्वेण सङ्ख्यापूर्वस्य तत्पुरुषसंज्ञाविधिः द्विगुः इत्यनेन द्विगुसंज्ञाविधिः इत्याश्रयणे सति चकारमन्तरेणापि पर्यायेण प्रवृत्तिसिद्ध्या चकारस्य समुच्चयार्थत्वोपपत्तेः। नाम तत्र सङ्ख्यापूर्वो द्विगुश्च इत्यत्र पाठे चकारग्रहणस्य इतोपि प्राबल्यम् अथवा युक्तिः अत्र साधिता दृश्यते। उद्ग्रन्थस्थः अयं विचारः अत्र कृतः वर्तते। पुनः एकवारं पठामः। न च सङ्ख्यापूर्वो द्विगुश्च इति पाठे द्विगुतत्पुरुषसंज्ञयोः पर्यायेण प्रवृत्तिः स्यात्। अस्तु। अतः समुच्चयार्थं द्विगुश्च इति पृथक् सूत्रम् अस्ति वाच्यं, न एवं न वक्तव्यं। तत्र कारणं कथयति सङ्ख्यापूर्वः इति द्विगुः इति च योगौ विभज्य, नाम सूत्रद्वयं कृत्वा पूर्वेण सङ्ख्यापूर्वस्य तत्पुरुषसंज्ञाविधिः सङ्ख्यापूर्वस्य तत्पुरुषसंज्ञाविधिः द्विगुः इत्यनेन द्विगुसंज्ञाविधिः इत्याश्रयणे सति चकारम् अन्तरेणापि पर्यायेण प्रवृत्तिसिद्ध्या चकारस्य समुच्चयार्थत्वोपपत्तेः। आमां तदेव। नाम अत्र आहत्य यदि एकमेव सूत्रं कुर्याम तर्हि सङ्ख्यापूर्वो द्विगुश्च इत्यत्र चकारः कर्तव्यः एव। तद्विना नाम तत्र चकारोऽपि न भवतु, द्विगुश्च इति सूत्रमपि न भवतु, सङ्ख्यापूर्वो द्विगुः इति यथा सूत्रन्यासः अस्ति तथैव भवतु, परन्तु द्विगुश्च इति सूत्रं न भवतु तर्हि इष्टं न सिद्ध्यति। संज्ञाद्वयस्य समावेशो न भवति इति उच्यमानं वर्तते। संज्ञाद्वयस्य समावेशश्च इष्टः स च चकारग्रहण बलादेव भवति इति अत्र उक्तं वर्तते। एवं खलु। यद्यपि दीक्षितेन तत्र स्वबुद्धेः प्रयोगं कृत्वा एवं लाघवम् अत्र भवतीति सूत्रकारः शिक्ष्यमाणः अत्र वर्तते, तथापि
अस्तु युक्तिः अपि स्यात् नाम दीक्षितस्य वचने, तथापि वयं सूत्रकारापेक्षया दीक्षितवचने आदरं कर्तुं नैव शक्नुमः। कुतः? स्वतन्त्रस्य ऋषेः मुनेः वा नियन्तुम् अशक्यत्वात्। ऋषिः स्वकीयस्य शास्त्रस्य निर्माणे स्वतन्त्रः वर्तते। सः द्विगुश्च इति गुरुभूतं सूत्रं पृथक् कुर्यात् अथवा लाघवं पुरस्कृत्य सङ्ख्यापूर्वद्विगुश्च इत्यत्र चकारग्रहणं कुर्यात् इत्यत्र सः समर्थः। आम्, तत्र द्विगुश्च इति सूत्रम् अकृत्वा सङ्ख्यापूर्वद्विगुश्च इति सूत्रम् अपि क्रियते चेत् लाघवं भवितुम् अर्हति इति चिन्तनाय कश्चन अवसरः सूत्रकारेण अस्मभ्यं प्रदत्तः अस्मद्बुद्धिवैषद्यार्थम् इति अस्माभिः मत्वैव अत्र सूत्रकारः एव समर्थनीयः इति व्याकरणन्यायः, व्याकरणनयः, व्याकरणसमयः भवतु। अग्रे इदानीं वयं द्वितीया तत्पुरुषसमासं समासभेदेषु प्रथमसमासः तत्पुरुषस्य प्रथमभेदः अत्र उच्यमानः वर्तते, सः पठ्यते। प्रथमा तत्पुरुषः नाम सः न निर्दिष्टः, सः तत्पुरुषस्समानाधिकरणः कर्मधारयः इत्यत्र अग्रे अनुपदमेव वक्ष्यते। सम्यक् व्याख्याता इङ्गितं करोति। द्वितीयाश्रितद्वितीयान्तमिति मूले द्रष्टव्यम्। सूत्रमस्ति द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इत्यस्ति सूत्रम्। तत्र सूत्रस्य पदपरिचयः प्राप्तव्यः। द्वितीया इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति च तत्र तृतीयाविभक्तेः एकवचनान्तं रूपं भवति। तत्र श्रितश्च अतीतश्च पतितश्च गतश्च अत्यस्तश्च प्राप्तश्च आपन्नश्च श्रितातीतपतितगतात्यस्तप्राप्तापन्नाः तैः श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति इत्थम् इतरेतरयोगद्वन्द्वसमासः अस्मिन् पदे अवगन्तव्यः। समीचीनं। सुबामन्तर्ते वराङ्गवत्स्वर इत्यस्मात् सूत्रात् सुपु सः सुपा इति च सूत्रं, पुनः विभाषा इति अधिकारः, प्राकडारसमासः इत्यतः समासः, तत्पुरुषः इति च अधिकारः अधुनैव अस्माभिः पठितः, तस्यापि अत्र अनुवर्तनं भवति। किं कथयति व्याख्याता? द्वितीयान्तमिति नाम द्वितीयान्तम् इति अर्थः कुतः लब्धः कथयति? प्रत्यय नाम सूत्रार्थं सकृत् पश्यामः मूले। द्वितीयान्तं श्रितादिप्रकृतिकैः सुबन्तैः सह वा समस्यते, सः तत्पुरुषः इत्युच्यते। यत्र कथ्यते प्रत्ययग्रहणपरिभाषया लभ्यः तदन्तविधिः इति। नाम द्वितीयान्तम् इत्यर्थः कुतः लब्धः? द्वितीया नाम का? अम् औट्षस् इति द्वितीया। अम् औट्षस् नाम के? प्रत्ययाः। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति उच्यते। एवं खलु? अतः प्रकृते कृष्णन् श्रितः क्षन्तव्यः द्वितीयान्तम् इति अर्थः लभ्यते। प्रत्ययग्रहणे यस्मात् स विहितः तदादेशतदन्तस्य ग्रहणम् अथवा प्रत्ययग्रहणे तदन्ताः ग्राह्याः। द्वितीया इति ग्रहणेन प्रत्ययत्रयस्य ग्रहणं भवति। अम् औट्षस् इत्यस्य नाम द्वितीया भवति, अतः द्वितीया नाम प्रत्ययसमूहः विशेषः कश्चन, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अतः द्वितीयान्तम् इति अर्थः लब्धः भवति। सम्यक्। अग्रे कथयति ननु सुपा इत्यनुवृत्तं बहुवचनान्ततया विपरिणतं प्रत्ययग्रहणे परिभाषया सुबन्तपरम्। एवं खलु? प्रत्ययग्रहणपरिभाषया च प्रत्ययग्रहणे प्रकृतिप्रत्ययसमुदायग्रहणं लभ्यते। तथा च सुबन्तैः इत्यस्य सुप्
तत्प्रकृतिकसमुदायैः इत्यर्थः पर्यवस्यति। श्रितादिशब्दास्तु क्तप्रत्ययान्ताः एव न तु सुबन्ताः। एवं खलु तेषां सुबघटितसमुदायात्मकत्व अभावात् इत्यत आह श्रितादिप्रकृतिकैः सुबन्तैः नाम तादृशैः सुबन्तैः येषु ये सुपः विहिताः वर्तन्ते तेषां सुपां प्रकृतिः सूत्रे पठिताः श्रितादयः शब्दाः स्युः इत्यर्थः। एतन् विषयं सरलतया कथयामि चेत् तत्र सुप्सुपा इति अनुवर्तते खलु, तद् बहुवचनान्ततया विपरिणम्यते। तच्च शितादिभिः शब्दैः सह विशेष्यते, अतः शितादिप्रकृतिकैः सुबन्तैः इत्यर्थः अत्र लब्धः भवति। नाम प्रकृतिः नाम यस्मात् प्रत्ययः विधीयते, नाम अङ्गम् एव, सा च द्विधा भवति, धातुरूपा प्रातिपदिकरूपा च। अतः तादृशैः सुबन्तैः सह द्वितीयान्तं समस्यते येषु सुपां प्रकृतयः शितादयः भवन्ति। एवं खलु इति अत्र वक्तव्यस्य अभिप्रायः। द्वितीयान्तं शितादिप्रकृतिकैः सुबन्तैः सह वा समस्यते सः तत्पुरुषः भवति इत्युच्यते। एवं खलु कथयति शितादिशब्दाः शितादिप्रकृतिकेषु लाक्षणिकाः इति भावः। शितादिशब्दाः शितादिप्रकृतिकेषु लाक्षणिकाः सन्ति प्रकृते। एवं खलु कथयति गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक्सुबुत्पत्तेः इत्यस्य नायं विषयः। अग्रे इदं तत्र वचनं पठिष्यते तत्र तृतीयासमासपठनवेलायां। गतिकारकोपदानां कृद्भिः सह समासवचनं चेत् कर्तव्यं तर्हि तत् समासवचनं सुबुत्पत्तेः प्रागेव वक्तव्यं। तस्य महत्प्रयोजनं किञ्चन अग्रे चर्चयिष्यते अस्माभिः। तस्य अयं विषयः नास्ति। कुतः कर्तृकरणे कृता बहुलं साधनं कृता, साधनं नाम कारकं कृता इतिवत् कारकविशेष अनुपादानातिथि प्रौढमनोरमायां स्थितम् इति। नाम कर्तृकरणे कृता बहुलम् इत्यत्रत्य एव अयं विषयः। कः? गतिकारकोपदानां कृद्भिः सह समासवचनं प्राग् इति। एवं खलु तद् एषा पङ्क्तिः यदि सद्यः पूर्णतया न स्पष्टा, यतोहि अस्याः परिभाषायाः गतिकारकोपदानाम् इत्यादेः अवगमनात् परमेव अत्र किं कथयितुम् इष्यते ग्रन्थकारेण इत्यस्य विषयस्य स्पष्टता भविष्यति। तदर्थं कर्तृकरणे कृता बहुलमिति सूत्रं किञ्चन प्रतीक्षणीयं। यदि भवन्तः कर्तृकरणे कृता बहुलम् इति सूत्रं पठित्वा तत्रत्यं समग्रं विचारं च पठित्वा पुनः अत्रत्यम् एतं विषयं पठिष्यन्ते तदा अयं विषयः सर्वोपि स्पष्टः भवति। अतः यदि भवन्तः इच्छन्ति तर्हि अधुनैव कर्तृकरणे कृता बहुलम् इत्यत्र अङ्कन्या पादटिप्पण्यां लेखितुं शक्नुवन्ति यत् मया द्वितीयार्षितादिपतिततात्यस्थप्राप्तापन्नैः इति सूत्रगतव्याख्यायां यः विचारः कृद्भिः सह समासवचनम् इत्यादिपरिभाषामादाय कृतं वर्तते तद्वचनोपेतः विचारः पुनः सकृतपठनीयः इति भवतु। अग्रे कथयति न च शितादीनां समर्थविशेषणत्वात् तदन्तविधौ शब्दप्रकृतिकैः इत्यर्थलाभात् कृष्णं परमश्रित इत्यत्रापि समासः स्यादिति वाच्यं समासप्रत्ययविधौ तदन्तविधिप्रतिषेधात्। भवन्तः स्मरेयुः यदि तर्हि अस्माभिः येन विधिस्तदन्तस्य इति सूत्रपठनवेलायां तत्र तदन्तविधेः निषेधः कश्चन पठितः यत् समासप्रत्ययविधौ प्रतिषेधः। तत्र उदाहरणमपि अस्माभिः दृष्टमासीत्। कृष्णं श्रितः कृष्णश्रितः इति तु समासः भवति, परन्तु कृष्णं परमश्रितः इति श्रितान्तेन परमश्रित इति शब्देन सह समासो न भवति तदन्तविधेः निषेधबलात्। अतः सः
तदन्तविधेः निषेधः अत्र समासप्रसङ्गे अपि स्मर्तव्यः। अतः द्वितीयान्तस्य श्रितादिभिः सह एव समासः भविष्यति, न तु श्रितान्तैः कैश्चित् शब्दैः सह समासः अत्र शक्यते द्वितीयान्तस्य इति पठितं विषयम् अत्र वयं स्मरामश्चेत् तां परिभाषां येन विधिस्तदन्तस्य इति च व्यवस्थां तदन्तविधिव्यवस्थां तदन्तविधेः निषेधप्रपञ्चं च यदि स्मरामः तर्हि नूनमेव अत्रत्यः विषयः अपि अस्माकं स्फुटतां यास्यति। सम्यक्। अग्रे इति एतावत्पर्यन्तम् अर्थविषये विचारः प्रवृत्तः। सः तत्पुरुषः इत्यपि उक्तं खलु मूले, नाम इदं विधानम् एतेन यत्पदम् अस्माभिः साधयिष्यते सः तत्पुरुषः वर्तते इत्यपि अत्र अस्माभिः स्मर्तव्यं भवति। समीचीनम्। ततः अग्रे उदाहरणानि अधुना अस्माभिः अत्र द्रष्टव्यानि वर्तन्ते। कृष्णन्श्रित इति मूले कृष्णन्श्रितः इति उदाह्रियते खलु। कृष्णे आश्रितः, कृष्णः आश्रयः यस्य वर्तते, कृष्णस्य आश्रयं स्वीकृतवान् यः भवति सः कृष्णश्रुतः भवति। कथयति शयतेर्गतिविशेषार्थकत्वात् गत्यर्थः क्रमकृष्लिशंस्थासवसजनरुहजीर्यदिभ्यस्यति एकं सूत्रम् इति कर्तरिक्तप्रत्ययः इति कर्तरिक्तः इति कथयति व्याख्याता। सम्यक्। कृष्णन् श्रुतः इति नाम श्रिधातोः क्तप्रत्ययः एतेन सूत्रेण भवति। तदिदं च सूत्रं विस्तरेण अस्माभिः कृदन्तेषु पठिष्यते। सम्यक्। अग्रे कथयति नलोकाव्ययनिष्ठा खलर्थतॄणाम् इति कृद्योगषष्ठीनिषेधात् कर्मणि द्वितीया। एतां पङ्क्तिं भवन्तः सर्वथा अवगन्तुं शक्नुवन्ति, यतोहि विभक्त्यर्थप्रकरणे अस्माभिः एते विषयाः सविस्तरं पठिताः। अस्तु। अग्रे कथयति समासविधौ द्वितीया इति प्रथमानिर्दिष्टत्वात् कृष्णशब्दस्य पूर्वनिपातः। एवं खलु। कृष्णन्श्रितः इति लौकिकविग्रहः, अलौकिकविग्रहः कथं कृष्ण श्रितसु अथवा श्रितसु कृष्ण तर्हि कस्य पूर्वनिपातः भवतु इति चेत् प्रथमानिर्दिष्टं समास उपसर्जनं। तर्हि समासशास्त्रे प्रकृते प्रथमान्तं पदं किं द्वितीया, तेन विग्रहे कस्य निर्देशः क्रियते द्वितीयान्तस्य। द्वितीयान्तं किं कृष्णम्, अतः कृष्ण इति शब्दस्य पूर्वनिपातः अत्र भवति। सुब्लुक् इत्यादिकं विधाय कृष्णश्रित मेलनेन कृष्णश्रित ततः विभक्त्युत्पत्तिः भवति। कृष्णश्रितः इति प्रयोगः सिद्धः भवति। सम्यक्। एवमेव कृष्णशब्दस्य स्थाने शब्दान्तरं प्रयुज्यापि समासविधानानि अत्र वक्तुं शक्यानि। श्रितातीत अग्रिमः शब्दः भवति सूत्रे। अतीत इति शब्दः भवति खलु। तस्य उदाहरणमेकं दीयते। दुःखातीत इति मूले दुःखम् अतीतो दुःखातीत इत्यादिना अन्यानि अपि उदाहरणानि भवन्तः अवगच्छन्तु। स्वयमेव निर्मान्तु इति कथयन्नस्ति ग्रन्थकारः। दुःखम् अतीतं दुःखम् अतीतः नाम दुःखस्य समयं यः दृष्टवान् अस्ति, दुःखं सोढ्वा इदानीं स्वकीयं जीवनं जीवन्नस्ति, तादृशः कश्चन यः सः दुःखातीतः इति वक्तुं शक्यते। कथयति व्याख्यातः दुःखम् अतीत इति विग्रहः इणगतौ अतिपूर्वात् कर्तरिक्तप्रत्ययः नाम अतीतः इति शब्दः कथं सिद्ध्यति। अतीति उपसर्गः भवति, इणगतौ इति धातुः भवति, तस्मात् क्तप्रत्यये सति अति ईता सवर्णदीर्घः अतीता सुबुत्पत्तिः अतीतः इति प्रयोगः तत्र सिद्धो भवति। सम्यक्। ततः अग्रे
इत्यादि नाम अन्येपि शब्दाः सन्ति खलु। शितातीत पतित इति शब्दः अस्ति अग्रे, पतित गत अत्यस्त प्राप्त आपन्न इत्यादयः सन्ति खलु शब्दाः। एवं किल, कदाचित् एतेषाम् उदाहरणविषये व्याख्यात्रा अग्रे चर्चा क्रियेत, द्रक्ष्यामः। अन्यथा वयं स्वयं कानिचन उदाहरणानि पश्यामः। कथयति गर्तं पतित गर्तपतितः, मूलेन व्याख्यात्रा उदाहरणं प्रस्तूयमानं वर्तते। पत्ल गतौ इति क्तप्रत्ययः इति क्तः, पत्ल गतौ कर्तरिक्तः नाम पत्ल गतौ इति धातोः कर्तरिक्तप्रत्ययः विधीयते, पतधातोः क्तप्रत्ययः। तनिपति दरिद्रातिभ्यः सनो वेट्कत्वेन यस्य विभाषा इति इण्निषेधप्राप्तावपि अतएव निपातनादिट्। एतत् सर्वम् अग्रे पठिष्यते। तनिपति दरिद्रातिभ्यः सनो वेट्कत्वेन नाम तन धातुः अस्ति, पत धातुः अस्ति, दरिद्रा इति च धातुः वर्तते, अदादिगणे पठिष्यते। दरिद्रा इति धातुः। एतेभ्यः सनः वेट्कत्वं भवति, एवं खलु। यस्य च क्वचित् विकल्पेन इट् उक्तः भवति, तस्य क्तप्रत्यये परतः इडागमः न भवति। केन? यस्य विभाषा इत्यनेन सूत्रेण तदुच्यते। तच्च सूत्रं वयं विस्तरेण अग्रे पठिष्यामः। सम्यक् कथयति इति इणनिषेधः, इण्निषेधप्राप्तः भवति नाम तेन इण्निषेधप्राप्तिः भवति खलु। तर्हि पतितः इति प्रयोगस्तु न स्यादेव। पतित् इति प्रयोगविषये चर्चा क्रियमाणा वर्तते, एवं खलु। तर्हि तु पत्तः इति रूपं स्यात्, परन्तु तथा न भवति, पतितः इति भवति। कथयति अतएव निपातनादि इट् नाम निपातनवशात् अत एव अत्र इडागमः भवति। क्व निपातनमस्ति? सूत्रे निपातनमस्ति। कथं? शितातीतपतित पतित इति निपातनं कृतं वर्तते। अतः सूत्रकारस्य अस्य निपातनकारणादेव तत्र प्रकृते यस्य विभाषा इति निषेधः प्राप्तावपि इडागमः भवत्येव इति अस्माभिः अत्र अवधारणीयम्। सम्यक्। अतः तत्र गर्तपतितः इति एकं रूपं सिद्धं भवति। अग्रिमः शब्दः कः अस्ति? पतित गतशब्दः, तस्यापि उदाहरणं कथयति व्याख्याता। ग्रामं गतः, ग्रामगतः, अत्यस्तः इत्यस्ति अग्रे। पतित गतात्यस्त इति अस्ति खलु। तर्हि तत्र कथयति गतात्यस्त ग्रामम् अत्यस्तः, अत्यस्तः इत्यस्य अर्थमपि कथयति अतिक्रान्तः। ग्रामात्यस्तः अति उपसर्गपूर्वकात् असधातोः क्तप्रत्यये सति अस्त इति रूपस्य उदाहरणं नाम अत्यस्त इति शब्दः सिद्धः भवति इति भागः। अग्रिमः शब्दः कः? प्राप्त इति शब्दः। कथयति ग्रामं प्राप्तः, ग्रामप्राप्तः। अन्तिमः शब्दः कः? आपन्न इति शब्दः। संशयमापन्नः, संशयापन्नः इति अन्यान्यपि उदाहरणानि अत्र अवगन्तव्यानि इति अस्य ग्रन्थकारस्य व्याख्याग्रन्थकारस्य अभिप्राय इत्यर्थः। समीचीनम् इति सूत्रस्थः कश्चन विषयः। अधुना तावत् प्रकृते किञ्चन वार्तिकमुच्यते। व्याख्याता इङ्गितं करोति गम्यादीनामिति मूले उक्तं गम्यादीनामुपसङ्ख्यानम् इत्युच्यते। तत्र गम्यादीनाम् इति प्रथमा षष्ठीविभक्तेः बहुवचनान्तम् इदं पदं भवति। सम्यक्। उपसङ्ख्यानम् इति प्रथमान्तं भवति। गम्यादिषु केचन शब्दाः पठिताः वर्तन्ते। तेषां योगे तत्र व्याख्याता वार्तिकस्य अर्थं कथयन् अस्ति पश्यन्तु। गम्यादिप्रकृतिकैः सुबन्तैरपि द्वितीयान्तं समस्यते इति। एतावता तु शितादिप्रकृतिकैः सुबन्तैः द्वितीयान्तं समस्यते इत्युक्तं खलु। इदानीं गम्यादिप्रकृतिकैः सुबन्तैः अपि द्वितीयान्तं समस्यते
इत्युच्यमानं वर्तते। सम्यक् कथयति सः तत्पुरुष इति यावत् सम्यक् इत्यस्ति विषयः। उदाह्रियते ग्रामं गमीति इति। ग्रामं गमी ग्रामगमी इत्यस्ति। कथयति गमेः गमेरिनिः इति नाम गमी शब्दः कथं सिद्धः तद् कथयति। गमेरिनिः इति औणादिक इनि प्रत्ययः नाम गम धातोः इनि प्रत्ययो भवति। गमिन् इति शब्दः सिद्धः भवति। सुप्रत्यये सति प्रथमाविभक्तेः एकवचने गमी इति रूपं सिद्धं भवति। कथं सिद्धं भवति इति शब्दाधिकारे अस्माभिः विस्तरेण पठितमस्ति शौच इत्यादिभिः सूत्रैः इन्हन् पुषारिमणांशौ इत्यादिभिश्च। अस्तु कथयति स च भविष्यतिगम्यादयः इति वचनात् भविष्यतिकाले भवति। कः इनि प्रत्ययः अकेनोर्भविष्यदाधमरण्ययोः इति कृद्योगषष्ठीनिषेधात् कर्मणि द्वितीया पठितम् अस्ति सूत्रं पूर्वं क्लेशः नास्ति अवगमने। सम्यक् ग्रामं गमिष्यन् इत्यर्थः कस्य ग्रामं गमी इत्येतस्य अतः अत्रापि समासः वार्तिकेन भवति ग्रामगमी इत्युच्यते। सम्यक् गम्यादिषु अन्यः एकः शब्दः बुभुक्षुः। कथयति अन्नं बुभुक्षुरिति मूले उक्तं खलु अन्नं बुभुक्षुः अन्नबुभुक्षुः कथयति भुजेः सन् नाम भुजधातोः सनि बुभुक्षुः इति रूपं सिद्धं भवति। कथं सिद्धं भवति इति तु वयम् अग्रे पठिष्यामः। सम्यक् भुजेः सन् अग्रे कथयति सनाशंसभिक्ष उः एतेन सूत्रेण उप्रत्ययः विधीयते। सम्यक् ततः कथयति नलोकाव्ययनिष्ठा खलर्थप्रणाम् इति कृद्योगषष्ठीनिषेधात् कर्मणि द्वितीया इत्युच्यते। एवं खलु इदमपि विधानं पूर्वं पठितं वर्तते। कथयति बुभुक्षुशब्दः गम्यादौ पठितः इति भावः नाम गम्यादिषु अस्य शब्दस्यापि अन्तर्भावः क्रियते इत्युच्यते। अतः अन्नबुभुक्षुः इति रूपं सिद्धं भवति। एवं खलु अपि च गम्यादिगणे एते एव शब्दाः एतत् शब्दद्वयमेव अस्ति इति कदाचित् इदमित्थन्तया वक्तुं न पारयामः यतोहि इदं तु वार्तिकम्। अतः प्रयोगानुरोधेन शिष्टप्रयोगमनुसृत्य प्रकृते गम्यादिगणे शब्दानाम् अन्तर्भावः कर्तुं शक्यः इति वयं चिन्तयामः। अतः अन्ये अपि प्रयोगाः अत्र कर्तुं शक्याः परन्तु शिष्टचेष्टिता एव अस्मदादयः ये शिष्टकोटौ नान्तर्भवन्ति ते तु किमपि किमपि कल्पयित्वा तत्र द्वितीयान्तस्य येन केनापि शब्देन सह समासं कर्तुं नार्हाः इति काचित् मर्यादा अस्माकं व्याकरणशास्त्रीया भवति। समीचीनं। ततः एतद्वार्तिकगतः अपि विशेषः अत्र सम्पन्नो भवति। अधुना वयम् अग्रिमं सूत्रमत्र पठामः। अग्रे सूत्रं वर्तते स्वयं तेन इत्यस्ति। स्वयम् इति मान्तम् अव्ययं भवति। तेन इति तृतीयान्तं तृतीयाविभक्तेः एकवचनान्तं रूपं भवति। सम्यक् अतः अत्र अनुवृत्तिं विचार्य सूत्रार्थं द्रष्टुं शक्नुमः। तत्र सुबामन्त्रितपराङ्गवत्स्वर इत्यतः सुप् सः सुपा समासः विभाषा तत्पुरुषः इत्यादयः अनुवृत्तयः लभ्यन्ते। व्याख्याता कथयति क्तप्रत्ययान्तप्रकृतिकसुबन्तेन तादृशं सुबन्तं यत् क्तप्रत्ययान्तं भवति यस्य तादृशं सुबन्तं यस्य प्रकृतिः क्तप्रत्ययान्ता भवति एवं वक्तव्यं वस्तुतः। तेन नाम तादृशेन सुबन्तेन स्वयम् इति अव्ययं समस्यते सः तत्पुरुषः इत्यर्थः। एवं खलु सः तत्पुरुषो भवति। सम्यक्
अग्रे कश्चन विशेषः उच्यते। द्वितीया इति न सम्बध्यते। अयोग्यत्वात् कथयति स्वयम् इति अव्ययस्य आत्मना इत्यर्थकस्य कर्तृशक्तिप्रधानतया तृतीयायाः एव उचितत्वादिति भावः। स्वयम् इत्यव्ययस्य समासे असमासेऽपि को भेदः? अस्तु, नाम एषः गतपङ्क्तिः अवगता खलु। नाम प्रधानं स्वयमिति अव्ययं भवति, अतः द्वितीया तु कर्तरि न सुतरां भवति, अतः द्वितीयाश्रितात् इत्यादितः द्वितीया इत्यस्य अनुवर्तनम् अत्र नैव शङ्क्यम् इत्युच्यते। सम्यक्। अग्रे कथयति स्वयम् इत्यस्य समासे असमासेऽपि को भेदः? नाम समासः कृतश्चेत् न कृतश्चेदपि कः भेदः भोः? स्वयं कृतः इति पृथक् वदामः अथवा स्वयं कृतः इति समासं कृत्वा वदामः, भेदः कः? किमर्थः समासः? कथयति को भेदः इति पृच्छ्यते। असमासेऽपि अव्ययादाप्सुपः इति लुकः प्रवृत्तेः, नाम असमासेऽपि लुक् तु भवत्येव खलु। स्वयमिति असमासावस्था अस्ति चेत् ततः उत्पन्नः सुप् लुकं प्राप्नोत्येव खलु। समासेऽपि लुगेव खलु करिष्यते, इतः अधिकं किम्? अतः स्वयम् इत्येतस्य क्तान्तेन सह समासेन किं वा साध्यते? कथयति इति लुकः प्रवृत्तेः इत्यतः आह, नाम प्रयोजनं कथ्यते। भोः समासे प्रयोजनमस्ति। किं कथ्यते? स्वयं कृतस्य अपथ्यं स्वायङ्कृतिरिति स्वायङ्कृतिः इति तद्धितान्तस्य शब्दस्य सिद्धिः अत्र प्रयोजनं भवति भोः इत्युच्यते। कथयति स्वयङ्कृतस्य अपत्यमित्यर्थे अत इय इति स्वयङ्कृतशब्दात्, अत इय इति तद्धितेषु पठिष्यते अग्रे। स्वयङ्कृतशब्दात् षष्ठ्यन्तात् ई, नाम ई प्रत्यये तद्धितान्तप्रातिपदिकावयवत्वात् सुब्लुकी, एवं खलु। तर्हि नाम स्वयङ्कृतस्य अपथ्यम् इत्येतस्मिन् अर्थे स्वयङ्कृतङस् इञ, स्वयङ्कृत इञ इत्यवस्थायां तत्र कथयति यस्येजिति कारलोपे स्वयङ्कृत् इ आदिवृद्धौ केन तद्धितेषु चामादे, अतः आदिः अचकः वकारोत्तरवर्ति तस्य वृद्धिः, तस्य स्थाने आ आगच्छति। स्वायं कृत् मकारस्य अनुस्वारः स्वायङ्कृत् इ, स्वायङ्कृति शब्दः सिद्धः भवति। सम्यक्। कथयति समासाभावे तु कृतशब्दस्यैव षष्ठ्यन्तत्वात् ततः ई ऋकारस्य आदिवृद्धौरपरत्वे स्वायङ्कार्तिः इत्येव स्यादिति भावः अनिष्टः, अनिष्टत्वं स्यात्। नाम अनिष्टप्रयोगः स्वयङ्कार्तिः इति स्यादिति समासः न स्यात्। स्वायङ्कृतिः इति प्रयोगः तथितान्तः सिद्धः भवति चेदर्थम् अयं समासः अपेक्षितः एव इत्युच्यते। सम्यक्। अग्रे कथयति वस्तुतस्तु असामर्थ्यादिह न तद्धितः। क्व? स्वयं कृतस्य अपथ्यं यदि समासः नास्ति चेदपि असामर्थ्यात् तत्र तद्धितप्रत्यये एव न भवति। स्वयङ्कृतशब्दस्य समासस्वरः प्रयोजनम्, अतः स्वयङ्कृतशब्दः यः वर्तते तस्य तु समासस्वरः प्रयोजनं भवति। समासस्य इति स्वरप्रकरणे अग्रे पठिष्यते अस्माभिः इत्युच्यते। नाम तत्त्वम् इदं वर्तते, नाम अत्र समासविधानस्य स्वारस्यं तत्त्वमिदं वर्तते इत्युच्यते। सम्यक्। समासस्वरप्रयोजनं तु स्वरप्रकरणपठनवेलायां विस्तरेण अस्माभिः पठिष्यते इति अस्माभिः बुद्धौ स्थापनीयम्। सम्यक्। इति एतावान् विशेषः एतस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, मूले व्याख्यायां च उक्तं खट्वाक्षेपे इति। खट्वा इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति पदम्, आकारान्तं स्त्रियां। क्षेपे इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। अग्रे कथयति तेन इत्यनुवर्तते।
तेन इत्येतस्य अनुवर्तनमत्र भवति। अपि च किं अनुवर्तते तदेव सुप् सः सुपा समासः तत्पुरुषः द्वितीया तेन इत्येताः अनुवृत्तयः च अत्र लभ्यन्ते। अग्रे कथयति प्रत्ययग्रहणात् तदन्तविधिः। प्रत्ययग्रहणपरिभाषया तदन्तविधिः अत्र भवति। नाम प्रत्ययः खलु अतः क्षेपो निन्दा। क्षेपः कः? निन्दा। द्वितीया इति सुपा इति च अनुवर्तते। अस्तु, तदुभयमपि प्रत्ययग्रहणपरिभाषया तदन्तपरं सत् प्रकृतिप्रत्ययसमुदायपरम्। अस्तु, खट्वा शब्दस्य च समुदायात्मकत्व असम्भवात्। अत्र खट्वा शब्दः तप्रत्ययान्तशब्दश्च तत्प्रकृतिके लाक्षणिक इत्यतः आहा सम्यक्। खट्वा प्रकृतिमिति सूत्रार्थः द्रष्टव्यः। खट्वा प्रकृतिकं द्वितीयान्तं नाम तादृशं द्वितीयान्तं पदं यस्य द्वितीयान्तस्य पदस्य प्रकृतिः खट्वा इति भवति। सम्यक्। प्रत्ययस्तु तत्र अम् इत्येव भविष्यति, खट्वाम् इति। द्वितीयान्तं तान्तप्रकृतिकेन सुबन्तेन नाम तादृशेन सुबन्तेन यस्य सुबन्तस्य प्रकृतिः तान्तं भवति, तत्प्रत्ययान्ता भवति। सम्यक्। समस्यते निन्दायां समासः अयं भवति, परन्तु निन्दार्थः निन्दाप्रसङ्गः तत्र गम्यमानः स्यात् इत्यर्थः। सम्यक्। ततः तत्र अग्रे उदाह्रियते खट्वारूढो जाल्म इति। एवमस्ति। तत्र खट्वारूढः जाल्मः। जाल्मः नाम तत्र क्षेपवाचकः शब्दः दुष्टार्थे प्रयुज्यते। जाल्मः इति उर्दू मध्ये जालिम् इति शब्दः प्रायः संस्कृतस्य जाल्म इति शब्दादेव आगतः स्यात् इति उच्यते मया। तथ्यानि तु द्रष्टव्यानि। अस्तु, कथयति जाल्मो असमीक्ष्यकारी इत्यमरः। इतोपि स्पष्टतया कथयति असमीक्ष्यकारी नाम समीक्ष्य यः कार्यं न करोति, सम्यक्तया विचार्य कार्यं न करोति, सः जाल्मः भवति। खट्वा अम् आरूढस् इति अलौकिकविग्रहः। सम्यक्। लौकिकविग्रहस्तु नास्ति इत्यतः आह नित्यसमासोऽयं नाम समासे सत्येव निन्दा गम्यते खलु। तत् कुत इत्यतः आह न हि वाक्येन निन्दावगम्यते। मूले पश्यन्तु, खट्वारूढः जाल्मः नित्यसमासोऽयं न हि वाक्येन निन्दावगम्यते। वाक्येन निन्दा नावगम्यते, समासे सत्येव निन्दावगम्यते। कथयति वृत्त्यर्थबोधकं वाक्यं लौकिकविग्रहः अग्रेपि वक्ष्यते सर्वसमासार्थप्रकरणे। तत्र खट्वाम् आरूढः इति वाक्यं हि गृहस्थाश्रमिणी निन्दां न गमयति। खट्वाम् आरूढः इति यद्वाक्यमस्ति नाम असमस्तावस्थाया वर्तते अथवा असमासावस्थाया वर्तते। तत्र वाक्यं यद् भवति तत्तु गृहस्थाश्रमिणी नाम गृहस्थाश्रमी यः वर्तते तस्मिन् निन्दां न गमयति, नाम तस्य निन्दा तत्र न भवति। खट्वारूढः इति समासस्तु रूढ्या निन्दां गमयति। रूढ्यः नाम तथा रूढिः वर्तते, प्रयोगः तथा वर्तते। तथा च भाष्यम् अधीत्य स्नात्वा गुर्वनुज्ञातेन खट्वा आरोढव्या। खट्वा नाम तदेव गृहस्थाश्रमे प्रवेष्टव्यं। यस्तावद् अन्यथा करोति सः खट्वारूढोऽयं जाल्म इत्युच्यते इति। अत्र जाल्म इत्यनेन उद्वृत्तः नाम चरित्रहीनः अयं शब्दः रूढः अवयवार्थे तु न अभिनिवेष्टव्यम् इति सूचितम्। एवं खलु। नाम गुरोः अनुज्ञां न स्वीकरोति, सद्यः वेदाध्ययनमेव कुर्वन्नस्ति, गुरुं न पृच्छति,
पितरौ अपि न पृच्छति, समावर्तनसमयं न प्रतीक्षते, ततः पूर्वमेव क्वचित् काञ्चित् दृष्ट्वा प्रेमादिप्रसङ्गम् आरभ्य विवाहं समापयति। तया सह सर्वविधं सम्बन्धं कृत्वा कथयति, अहं तु गृहस्थे प्रविष्टः, गुरवः न पृष्टाः, मातरः न पृष्टाः, पितरः न पृष्टाः, ब्रह्मचर्याश्रमसम्पूर्त्यै प्रतीक्षा न कृता, विधिवतसमावर्तनसंस्कारश्च न कृतः, तादृशः यः सः खट्वारूढः भवति, सः जाल्मः भवति, तत्र निन्दा गम्यमाना भवति, तादृशसन्दर्भे खट्वा इत्येतस्य द्वितीयान्तस्य क्तान्तशब्देन सह आरूढ इति शब्दः आङ्-उपसर्गपूर्वकरूढधातोः क्तप्रत्ययान्तः शब्दः आरूढ इति भवति। अतः क्तान्तेन शब्देन सह समस्यते इति तत्र सूत्रस्य उदाहरणस्य अर्थः सविस्तरम् अस्माभिः अत्र अवगन्तुं शक्यः। सम्यक्। तत्र काशिकाग्रन्थे अपि इदमेव उदाहरणं तत्र दृश्यते। नाम भाष्यकारः एव स्वयम् इदम् उदाहरणं कथयन्नस्ति, तर्हि कुतः वा काशिकाग्रन्थे अपि न स्यात्? अवश्यमेव स्यात्। तथापि सकृत् पश्यामः। खट्वा प्लुतः इत्यपि अस्ति एकम् उदाहरणं तत्र प्रदत्तं। सर्व एव अविनीतः खट्वारूढ इत्युच्यते, खट्वारूढो जाल्मः, खट्वा प्लुतः इत्यपि उक्तं वर्तते। अपथप्रस्थितः इत्यर्थः काशिकाकारः कथयति। तस्य खट्वा प्लुतः इत्येतस्य अपथप्रस्थितः नाम समीचीनः पन्थाः यः नास्ति, तादृशं पन्थानं प्रतिष्ठते अथवा पन्थानमनुसरति, तादृशं दुष्टं पन्थानमनुसरति सः खट्वा प्लुतः इति उदाहरणान्तरमपि ग्रन्थान्तरे दृश्यते। भवतु इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं भवति सामि। सामि इति अव्ययं भवति, अव्ययरूपमिदं पदं भवति। व्याख्याता कथयति, सामि इति अव्ययम् अर्धे वर्तते, नाम अर्धम् इत्येतस्मिन् अर्थे सामि इति अव्ययं प्रयुज्यते। सुप् सह सुपात् समासः तत्पुरुषः विभाषा स्वयं क्तेन इत्यतः क्तेन इति च पदमत्र अनुवर्तते। व्याख्याता किं कथयति पश्यामः। सामि इति अव्ययम् अर्धे वर्तते, तत् नाम किं? सामि इति अव्ययं क्तान्तप्रकृतिकसुबन्ध्येन समस्यते इत्यर्थः। क्तेन इत्यनुवर्तते खलु, अतः सामीकृतम् इति उदाहरणं दीयते। तत्र अर्धं कृतम् इत्यर्थः सामीकृतं। तर्हि अत्र सामि इत्यनेन क्तान्तस्य उदाहरणं, क्तान्तस्य समासः भवति। एवं खलु। अग्रे कथयति, समासाभावे तु तद्धितवृत्तौ सामिकार्तिरिति स्यादिति भावः। अपेक्षितं किम्? सामीकृतिः नाम सामीकृतस्य अपत्यं वा अथवा अन्यस्मिन् अर्थे वा इञ्प्रत्यये सति तथैव विचारः, यथा स्वायङ्कृतिः इत्यत्र कृतः। सामिकार्तिः इति स्यात्, अपेक्षितं तु सामीकृतिः इति। अतः समासः उक्तः इति विशेषः अत्रत्यः। सम्यक्। इदानीम् अग्रिमं सूत्रं वयं प्रविशामः। अग्रे सूत्रं भवति कालाः इति। कालाः इत्येतस्मिन् सूत्रे एकमेव पदं भवति। काल इत्येतस्य शब्दस्य बहुवचनान्तं, प्रथमाविभक्तेः बहुवचनान्तम् इदं पदं भवति कालाः इति। सम्यक्। तत्र आम्, सुप् सह सुपा समासः विभाषा तत्पुरुषः, किञ्च द्वितीयाश्रितेत्यादिसूत्रात् द्वितीया इत्यनुवर्तते, स्वयं क्तेन इत्यतः क्तेन इति च अनुवर्तते। व्याख्याता अपि कथयन्नस्ति क्तेन इत्यनुवर्तते एव। ततः मूले अपि उक्तं खलु क्तेन इत्येव। सम्यक्। इतः अग्रे अस्य अर्थः उक्तः वर्तते। कश्च अस्य अर्थः भवति, कानि अत्र उदाहरणानि भवन्ति।
के च अत्र सिद्धान्ताः भवन्ति तत्सर्वमपि वयम् अग्रिमे पाठे सविस्तरं पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। तत्र अस्तु। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्पुरुषसमासप्रकरणस्यास्य प्रथमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।